आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमखन्तारं वन्दे लङ्काभयङ्करम्। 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 आञ्जननन्दं
जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं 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 जानकीशोकनाशनं
जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं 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 जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम्
आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम्
आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम् आञ्जननन्दं वीरं जानकीशोकनाशनं कपिशमक्षन्तारं वन्दे लङ्काभयङ्करम्